नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः षष्ठतमः श्लोकः अहमत्र पठामि। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। अथ श्लोकस्य पदच्छेदः। अजः अपि सन् अव्ययात्मा भूतानाम् ईश्वरः अपि सन् प्रकृतिं स्वाम् अधिष्ठाय सम्भवामि आत्ममायया। अनन्तरं श्लोकस्य अन्वयः। अजः अव्ययात्मा सन्नपि भूतानाम् ईश्वरः सन् अपि स्वां प्रकृतिमधिष्ठाय आत्ममायया सम्भवामि। अथ श्लोकस्य सारांशश्च। अहं श्रीभगवान् अर्जुनं प्रति इत्थम् उवाच। अहं जननमरणरहितः सर्वचराचराणां नाथश्च भवामि, तथापि स्वप्रकृतिम् आश्रित्य स्वमायाशक्त्या जनिं प्राप्नोमि च। धन्यवादः।